अष्टोत्तर अष्टोत्तरशतनामावलि पठिस्तुन्नवारु बालसुब्रह्मण्यं कलवलपल्लि ध्यानं वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वकार्येषु सर्वदा विद्यागणपतये नमः ॐ विघ्नहराय नमः ॐ गजमुखाय नमः ॐ अव्ययाय नमः ॐ विज्ञानात्मने नमः ॐ यत्कायाय नमः ॐ विश्वाकाराय नमः ॐ विनायकाय नमः ॐ विश्वसृजे नमः ॐ विश्वभुजे नमः ॐ विश्वसंहर्त्रे नमः ॐ विश्वगोपनाय नमः ॐ विश्वानुग्रहकाय नमः ॐ विश्वानुग्रहकाय नमः ॐ सत्याय नमः ॐ शिवतुल्याय नमः ॐ शिवात्मजाय नमः ॐ विचित्रनक्तनाय नमः ॐ वीराय नमः ॐ विश्वसन्तोषवर्धनाय नमः विमर्शिने नमः ॐ विमलाचाराय नमः ॐ विस्वाधाराय नमः ॐ विधारणाय नमः ॐ स्वतन्त्राय नमः ॐ सुलभाय नमः ॐ स्वच्छाय नमः ॐ सुमुखाय नमः ॐ सुखबोधकाय नमः सूर्याग्निशिदृशे नमः ॐ सोमकलाचूडाय नमः ॐ सुखासनाय नमः ॐ स्वप्रकाशाय नमः ॐ सुधा नमः ॐ स्वयं व्यक्ताय नमः ॐ स्मृतिप्रियाय नमः ॐ शिक्तीय नमः ॐ शङ्कराय नमः ॐ शम्भवे नमः ॐ प्रभवे नमः ॐ विभवे नमः ॐ उमासुताय नमः ॐ शान्ताय नमः शतमकाराध्याय नमः ॐ चितुराय नमः ॐ चक्रनायकाय नमः ॐ कालजिते नमः ॐ करुणामूर्तये नमः य नमः ॐ शास्वताय नमः ॐ सुभाय नमः ॐ उग्रकर्मणे नमः ॐ उदितानन्दिने नमः ॐ शिवभक्ताय नमः ॐ शिवान्तराय नमः ॐ चैतन्यधृतये नमः ॐ अव्यग्राय नमः ॐ सर्वज्ञाय नमः ॐ सर्वशत्रुभृते नमः ॐ सर्वाग्राय नमः ॐ समरानन्दिने नमः ॐ संसिद्धगणनायकाय नमः ॐ साम्बप्रमोदकाय नमः ॐ वज्रिणे नमः ॐ मनो मोदकप्रियाय नमः ॐ एकदन्ताय नमः ॐ बृहत्कुक्षये नमः ॐ दीर्घतुण्डाय नमः ॐ विकर्णकाय नमः ॐ ब्रह्माण्डकन्दुकाय नमः चित्रवर्णाय नमः ॐ चित्ररथासनाय नमः ॐ तेजस्विने नमः ॐ तीक्ष्णधिषणाय नमः ॐ शक्तिवृन्दनिषेविताय नमः ॐ परापरोद्ध प्राणनाथाय नमः ॐ हृते नमः ॐ स्पष्टाय नमः ॐ वैखरीजनकाय नमः ॐ सुचये नमः ॐ धर्मप्रवर्तकाय नमः ॐ कामाय नमः ॐ भूमिस्फुरितविग्रहाय नमः तपस्विने नमः ॐ तरुणोल्लासिने नमः ॐ योगिनी भोगतत्पराय नमः ॐ जितेन्द्रियाय नमः ॐ जयश्रीकाय नमः ॐ जन्ममृत्युविदारणाय नमः जगदुरवे नम ओं अमेयात्म नम ओं जिंगमस्तावरात्मकाय नम ओं नमस्कार प्रियाय नम ओं नातभेदिभेदाए नम ओं नयविदे नम ॐ समदृशे नमः ॐ सूराय नमः ॐ सर्वलोकैकशासनाय नमः ॐ विशुद्धविक्रमाय नमः ॐ वृद्धाय नमः ॐ समृद्धाय नमः ॐ ससुहद्गणाय नमः सर्वसाक्षिणे नमः ॐ सदानन्दिनी नमः ॐ सर्वलोकप्रियङ्कराय नमः ॐ सर्वातीताय नमः ॐ समरसाय नमः ॐ सत्यावासाय नमः ॐ सताङ्गतये नमः